महेन्द्र उवाच। देवि त्वां स्तोतुमिच्छामि साध्वीनां प्रवरां वरां। परात्परां च परमां नहि स्तोतुं क्षमोऽधुना। स्तोत्राणां लक्षणं वेदे स्वभावाख्यानतः परम्। न क्षमप्रकृतिं वक्तुं गुणानां तव सुव्रते। शुद्धसत्त्वस्वरूपा त्वं कोपहिंसा विवर्जिता। न च शप्तो मुनिस्तेन व्यक्तया च त्वया यतः। त्वं मया पूजिता साध्वी जननी च यथादितिः। दयारूपा च भगिनी क्षमारूपा यथा प्रसू। त्वया मे रक्षिता प्राणा पुत्रदारा सुरेश्वरी। अहं करोमि त्वां पूज्यां मम प्रीतिश्च वर्धते। नित्यं यद्यपि पूज्या त्वं भवेत्र जगदम्बिके। तथापि तव पूजां वै वर्धयामि पुनः पुनः। ये त्वामाषाढसङ्क्रान्त्या पूजयिष्यन्ति भक्तितः। पञ्चम्यां मनसाख्याया मासान्ते वा दिने दिने। पुत्रपौत्रादयस्तेषां वर्धन्ते च धनानि च। यशस्विनः कीर्तिमन्तो विद्यावन्तो गुण।